अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 21 श्लोकास् 1 to 20। अथ एकविंशोऽध्यायः। विदुर उवाच स्वायम्भुवस्य च मनोः वंशः परमसम्मतः कथ्यतां भगवन् यत्र मैथुनेनैधिरे प्रजाः प्रियव्रतोत्तानपादौ सुतौ स्वायम्भुवस्य वै यथा धर्मं जुगुपतुः सप्तद्वीपवतीं महीं तस्य वै दुहिता ब्रह्मन् देवहूतीति विश्रुता पत्नी प्रजापतेरुक्ता कर्दमस्य त्वया नघ तस्यां स वै महायोगी युक्तायां योगलक्षणैः ससर्ज कतिधा वीर्यं तन्मे शुश्रूषवे वद रुचिर्यो भगवान् ब्रह्मन् दक्षो वा ब्रह्मणः सुतः यथा ससर्ज भूतानि लब्ध्वा भार्याञ्च मानवीम्। मैत्रेय उवाच प्रजासृजेति भगवान् कर्दमो ब्रह्मणोदितः सरस्वत्यां तपस्तेपे सहस्राणां समादश ततः समाधियुक्तेन क्रियायोगेन कर्दमः सम्प्रपेदे हरिं भक्त्या प्रपन्नवरदाशुषम् तावत् प्रसन्नो भगवान् पुष्कराक्षः कृते युगे दर्शयामास तं क्षत्तः शाब्दं ब्रह्म दधद्वपुः स तं विरजमर्काभं सितपद्मोत्पलस्रजं स्निग्धनीलालकव्रात वक्त्राब्जं विरजोम्बरम् किरीटिनं कुण्डलिनं शङ्खचक्रगदाधरं श्वेतोत्पलक्रीडनकं मनस्पर्शस्मितेक्षणं विन्यस्तचरणाम्भोजम् अंसदेशे गरुत्मतः दृष्ट्वा खेवस्थितं वक्षः श्रियं कौस्तुभकन्धरम् जातहर्षोपतन्मूर्ध्ना क्षितौ लब्धमनोरथः गीर्भिस्त्वभ्यगृणात् प्रीति स्वभावात्मा कृताञ्जलिः ऋषिरुवाच जुष्टं पताध्या किल सत्वराशेः सांसिध्यमक्ष्णोस्तव दर्शनान्नः यद्दर्शनं जन्मभिरीड्यसद्भिः आशासते योगिनो रूढयोगाः ये मायया ते हतमेधसस्त्वत् पादारविन्दं भवसिन्धुपोतम् उपासते कामलवाय तेषां राशीशकामान्निरयेऽपि ये स्युः तथा स चाहं परिवोढुकामः समानशीलां गृहमेधधेनुम् उपेयिवान्मूलमशेषमूलं दुराशयः कामदुगाङ्घ्रिपस्य प्रजापतेस्ते वचसाधीशतन्त्या लोकः किलायं कामहतोऽनुबद्धः अहञ्च लोकानुगतो वहामि बलिञ्च शुक्लानिमिषाय तुभ्यं लोकांश्च लोकानुगतान् पशूंश्च हित्वा श्रितास्ते चरणातपत्रं परस्परं त्वद्गुणवादसीधु पीयूषनिर्यापितदेहधर्माः न तेजराक्षभ्रमिरायुरेषां तयोदशारं 300
षष्टिपर्व षण्येम्यनन्तच्छदि यत्रिणाभि कराळस्रोतो जगदाच्छिद्यधावत् एकस्वयं सञ्जगतस्य सृक्षयात् द्वितीययात्मन्नधियोगमायया सृजस्य पासि पुनर्ग्रसिष्यसे यथोर्णनाभेर्भगवन् स्वशक्तिभिः नैतद्बताधीशपदं तवेप्सितं यन्मायया नस्तनुषे भूतसूक्ष्मम् अनुग्रहायास्त्वपि यर्हि मायया लसत्तुलस्या तनुवा विलक्षितः। अथ श्रीमद्भागवत महापुराणं स्कन्दं 3 अध्यायं 21 श्लोकास् 21 to 40। तं त्वानुभूत्योपरतक्रियार्थं स्वमायया वर्तितलोकतन्त्रं नमाम्यभीक्ष्णं नमनीयपादसरोजमल्पीयसि कामवर्षम्। मैत्रेय उवाच ऋषिरुवाच इत्यव्यळीकं प्रणुतोऽब्जनाभः तमाबभाषे वचसामृतेन सुपर्णपक्षोपरि रोचमानः प्रेमस्मितोद्वीक्षण विभ्रमद्भ्रूः। श्रीभगवानुवाच विदित्वा तव चैत्यं मे पुरैव समयोजितत् यदर्थमात्मनियमैः त्वयैवाहं समर्चितः। न वै जातु मृषैव स्यात् प्रजाध्यक्षमदर्हणं भवद्विधेष्वतितरां मयि सङ्गृभितात्मनां। प्रजापतिसुतः सम्राट् मुनुर्विख्यातमङ्गलः ब्रह्मावर्तं योधिवसन् शास्ति सप्तार्णवां महीम्। सचेह विप्रराजर्षिः महिष्या शतरूपया आयास्यति दिदृक्षुस्त्वां परश्वो धर्मकोविदः। आत्मजामसितापाङ्गीं वयःशीलगुणान्वितां मृगयन्तीं पतिं दास्यति अनुरूपाय ते प्रभो। समाहितं ते हृदयं यत्रे मान् परिवत्सरान् सा त्वां ब्रह्मन्नृपवधूः काममाशु भजिष्यति। यात आत्मभृतं वीर्यं नवधा प्रसविष्यति। वीर्ये त्वदीये ऋषय आधास्यन्ति अञ्जसात्मनः। त्वञ्च सम्यगनुष्ठाय निदेशं उषत्तमः मयि तीर्थीकृताशेष क्रियार्थो मां प्रपत्स्यसे। कृत्वा दयाञ्च जीवेषु दत्त्वा चाभयमात्मवान् मय्यात्मानं सह जगत् द्रक्ष्यस्यात्मनि चापि माम्। सहाहं स्वांशकलया त्वद्वीर्येण महामुने तव क्षेत्रे देवहूत्यां प्रणेष्ये तत्त्वसंहिताम्। मैत्रेय उवाच एवं तमनुभाष्याथ भगवान् प्रत्यगक्षजः जगामबिन्दुसरसः सरस्वत्या परिश्रितात्। निरीक्षतस्तस्य ययावशेषसिद्धेश्वराभिष्ठुतसिद्धमार्गः आकर्णयन् पत्ररथेन्द्रपक्षैः
उच्चारितं स्तोममुदीर्णसामा अथ सम्प्रस्थिते शुक्ले कर्दमो भगवान् ऋषिः आस्ते स्म बिन्दुसरसि तं कालं प्रतिपालयन् मनुस्यन्दनमास्थाय शातकौम्भपरिच्छदम् आरोप्य स्वां दुहितरं स भार्यः पर्यटन्महीम् तस्मिन् सुधन्वन्नहने भगवान् यत्समादिशत् उपायादाश्रमपदं मुनेः शान्तव्रतस्य तत् यस्मिन् भगवतो नेत्राः न्यपतन् अश्रुबिन्दवः कृपया सम्परीतस्य प्रपन्नेऽर्पितया भृशम् तद्वै बिन्दुसरो नाम सरस्वत्या परिप्लुतं पुण्यं शिवामृतजलं महर्षिगणसेवितं पुण्यद्रुमलताजालैः कूजत्पुण्यमृगद्विजैः सर्वर्तुफलपुष्पाढ्यं वनराजिश्रियान्वितम्। अथ श्रीमद्भागवतमहापुराणं स्कन्दं 3 अध्यायं 21 श्लोकास् 41 to 56। मत्तद्विजगणैर्जुष्टं मत्तभ्रमरविभ्रमं मत्तबर्हिनटाटोपम् आह्वयन्मत्तकोकिलम् कदम्बचम्पकाशोक करञ्जवकुलासनैः कुन्दमन्दारकुटजैः चूतपोतैरलङ्कृतं कारण्डवैः प्लवैर्हंसैः कुररैर्जलकुक्कुटैः सारसैश्चक्रवाकैश्च चकोरैर्वल्गुकूजितं तथैव हरिणैः क्रोडैः श्वाविद्गवयकुञ्जरैः गोपुच्छैर्हरिभिर्मर्कैः नकुलैर्नाभिभिर्वृतं प्रविश्य तत्तीर्थवरम् आदिराजसहात्मजः ददर्श मुनिमासीनं तस्मिन् हुतहुताशनं विद्योतमानं वपुषा तपस्युग्रयुजाचिरं नातिक्षामं भगवतः स्निग्धापाङ्गावलोकनात् तद्व्याहृतामृतकला पीयूषश्रवणेन च प्रांशुं पद्मपलाशाक्षं जटिलं चीरवाससम् उपसंसृत्य मलिनं यथार्हणमसंस्कृतम् अथोटजमुपायान्तं नृदेवं प्रणतं पुरः सपर्यया पर्यगृह्णाः प्रतिनन्द्यानुरूपया गृहीतार्हणमासीनं संयतं प्रीणयन्मुनिः स्मरन् भगवदादेशम् इत्याहश्लक्ष्णया गिरा नूनं चङ्क्रमणं देव सतां संरक्षणाय ते वधाय चासतां यस्त्वं हरेः शक्तिर्हि पालिनी योर्केन्द्वग्नीन्द्रवायूनां यमधर्मप्रचेतसां रूपाणि स्थान आधत्से तस्मै शुक्लाय ते नमः न यदा रथमास्थाय जैत्रं मणिगणार्पितं विस्फूर्जच्चण्डकोदण्डो रथेन त्रासयन्नघान्
स्वसैन्यचरणक्षुण्णं वेपयन्मण्डलं भुवः विकर्षन् बृहतीं सेनां पर्यटस्यंशुमानिव तदैव सेतवः सर्वे वर्णाश्रमनिबन्धनाः भगवद्रचिता राजन् भिद्येरन् बत दस्युभिः अधर्मश्च समेधेत लोलुपैर्व्यङ्कुशैर्नृभिः शयाने त्वयि लोकोऽयं दस्युग्रस्तो विनङ्क्ष्यति तथापि पृच्छे त्वां वीर यदर्थं त्वमिहागतः तद्वयं निर्व्यलीकेन प्रतिपद्यामहे हृदा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे 21ोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। सद्गुरुनाथ महाराज की जय।